अस्याम शुभदितौ श्री भगवदाज्ञेया भगवत्कैंकर्य रूपं श्रीमन्नारायण प्रीत्यर्थं श्री रंगनाथ ब्रह्मणे नमः। ज्ञानम् आय चक्षसे यो वश्यवतमो रसः तस्य वाजयते हनः उशतीरिव मातरः तस्मा अरंगमामवः क्षयाय जिन्वता आपो जनयता च नः। तस्य वाजयते हनः उशतीरिव मातरः तस्मा अरंगमामवः यस्य क्षयाय जिन्वता आपो जनयता च नः। ॐ शन्नामि विश्वशं वरुणः शन्नो भवत्पर्यमां शन्न इन्द्रो देवायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमित्यं वदिष्यामि तन्मामवतो तद्वक्तारमवतो अवेक्षान्तिश्चान्तिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनोभिः व्यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेभिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। अतादस्सगंहिताय उपनिषदं व्याख्यातोरुत्तररूपम् आकार्यं भवावाजस्य सङ्गते आप्यायस्व समेतुते विश्वतः सोमवृष्टियं भवावाजस्य सङ्गते आप्यायस्व समेतुते विश्वतः सोमवृष्टियं भवावाजस्य सङ्गते ॐ आप्यायस्व समेतुते विश्वतः सोमवृष्टियं भवावाजस्य सङ्गते क्षीरेणास्वपयामि ॐ आप्यायस्व समेतुते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गते आप्यायस्व समेतुते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गते आप्यायस्व समेतुते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गते क्षीरेणस्तपयामि ॐ आप्यायस्व समेतुते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गते क्षीरेणस्तपयामि कर्णे विश्रुणयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः चिरैरङ्गैः सुष्ठुवागुंसस्तनोभिः व्यशयमदेवहितं यदायुः स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेभिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। सहना भवतु सहना भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। आवायुदेवताभ्यो नमः। क्षीरस्तवनाख्यं समर्पयामि मध्यमध्याचमयं समर्पयामि
अधुनानन्दरे परिमलपत्रपुष्पाणि समर्पयामि। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादः स भूमिं विश्वतो हृत्वा अत्यधिष्ठद्धशाङ्गुलम् पुरुष एवेदगम् सर्वम् यद्भूतम् यच्च भव्यम् उदामृतस्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अथोऽध्यायागश्च पौरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतम् दिवि त्रिपादो द्वपुनैः पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वम् व्यक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिष्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वसा वसन्तोऽस्याधीराज्यम् ग्रीष्मयिद्मः शरद्भविः सप्तास्यासन् परिदयः त्रिसप्तसमिदकृताः देवाय यज्ञम् तन्मानाः अबद्धन् पुरुषम् वशम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जाते तस्मात्मृतम् पृषदाज्यम् पशोगण्यान् ग्राम्याश्च ये शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यामासीदन्तरिक्षम् श्रीष्णोद्यौ समवर्तत पद्भ्याम् भूमिदिश श्रोत्राकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः तस्य